दशमस्कन्धः अथाशीतितमोऽध्यायः 80th chapter from sloka 28. श्रीभगवानुवाच अपि ब्रह्मन् गुरुकुलात् भवता लब्धदक्षिणात् समावृत्तेन धर्मज्ञ भार्योढा सदृशी न वा प्रायो गृहेषु ते चित्तम् अकामविहितं तथा प्रियसे विद्वन्धनेषु विदितं हि मे कुर्वन्ति कर्माणि कामैरहतचेतसः प्रकृतिर्दैवीर्यताहं लोकसंग्रहम् गुरुकुले वासं ब्रह्मन् स्मरसि नौ यतः विज्ञाय विज्ञेयं तमसः पारमश्नुते तत्कर्मणां साक्षात् विजातेरिह सम्भवः भाग्योऽङ्ग यत्राश्रमिणां यताहं यानदो गुरुः कोविदा ब्रह्मन् वर्णाश्रमवतामिह मया गुरुणा वाचा तरन्त्यञ्जो भवार्णवम् नाहमिज्या प्रजातिभ्यां तपसोपशमेन वा निष्क्रियं सर्वभूतात्मा गुरुशुश्रूषया यथा स्मर्यते ब्रह्मन् वृत्तं निवसतां गुरौ
अभिनस्मर्यते ब्रह्मण्यत्रं निवसतां गुरौ गुरुदारे चोदितानामिन्दनानयने क्वचित् गुरुदारे चोदितानामिन्दनानयने क्वचित् अभिनस्मर्यते ब्रह्मण्यत्रं निवसतां गुरौ गुरुदारे चोदितानामिन्दनानयने क्वचित् प्रविष्टानामहारण्यम् अपर्तौ सुमहद्विज महारण्यम् अपर्तो सुमहद्विजा प्रविष्टानाम् महारण्यम् अपर्तो सुमहद्विजा वातवर्षमभूत् तीव्रम् निष्ठुरास्तनयुत्नवः प्रविष्टानाम् महारण्यम् अपर्तो सुमहद्विजा सूर्यश्चास्तं गतस्तावत्तमसा चावृता दिशः निम्नकूलं जलमयं न प्राज्ञायत किञ्चन वृषं तत्र महानिलाम्बुभिः निहम्यमाना मुहुरम्बुसम्प्लवे दिशो विवन्दोपस्परस्परं वने गृहीतहस्ता परिबभ्रिमातुराः तद्विदित्वा उदिते रवो सान्दीपनिर्गुरुः अन्वेषमानो नः शिष्यानाचार्यः अपश्यदातुरान् अन्वेषमानो नः शिष्यान् आचार्यः अपश्यदातुरान् अहो ए पुत्रकायूयम् अस्मदर्थेति दुःखिताः आत्मा वै प्राणिनां प्रेष्टः तमनादृत्य मत्पराः एतदेव हि सत्शिष्यैः कर्तव्यं गुरुनिष्कृतम् यद्वै विशुद्धभावेन सर्वार्थात्मार्पणं गुरौ
द्विजश्रेष्ठाः सत्या सन्तु मनोरथाः छन्दांसि अयातयामानि भवन्त्विह परत्र च छन्दांसि अयातयामानि भवन्त्विह परत्र च वृत्तं विधान्यनेकानि वसतां गुरुवेश्मसु भोः अनुग्रहेणैव पुमान् पूर्णः प्रशान्तये ब्राह्मण उवाच किमस्माभिरनिर्वृत्तं देवदेव जगद्गुरो भवता सत्यकामेन येषां वासो गुरावभूत् ब्राह्मण उवाच किमस्माभिरनिर्वृत्तं देवदेव जगद्गुरो भवता सत्यकामेन येषां वासो गुरावभूत् यस्य छन्दोमयं ब्रह्मदेह आवपनं विभो छन्दोमयं ब्रह्मदेह आवपनं विभो यस्य छन्दोमयं ब्रह्मदेह आवपनं विभो श्रेयसां तस्य गुरुषु वासोऽत्यन्तविडम्बनम् श्रेयसां तस्य गुरुषु वासोऽत्यन्तविडम्बनम् श्रेयसां तस्य गुरुषु वासोऽत्यन्तविडम्बनम् यस्य छन्दोमयं ब्रह्मदेह आवपनं विभो श्रेयसां तस्य गुरुषु वासोऽत्यन्तविडम्बनम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्रीरामचरिते शीतितमोऽध्यायः उत्तरार्धे श्रीरामचरिते शीतितमोऽध्यायः उत्तरार्धे श्रीरामचरिते शीतितमोऽध्यायः श्रीमद्भागवते महापुराणे दशमस्कन्धे उत्तरार्धे श्रीरामचरिते शीतितमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।